ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಧನುರ್ಮಾಸದ ಬುಧವಾರದ ಈ ದಿನ ನಾವೆಲ್ಲರೂ ನರಸಿಂಹದೇವರ ಮಂತ್ರವೊಂದನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರದ ವಿಶೇಷತೆ ಈ ಮಂತ್ರವನ್ನು ಸ್ವತಃ ಶ್ರೀಕೃಷ್ಣ ದೇವರೇ ಹೇಳಿರುವುದು ಈ ಮಂತ್ರದಲ್ಲಿ ನರಸಿಂಹದೇವರು ಭಕ್ತವತ್ಸಲ ಎಂದು ತುಂಬಾ ಚೆನ್ನಾಗಿ ವರ್ಣಿಸಿದ್ದಾರೆ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಜಪಿಸಿದರೆ ಅಥವಾ ಕೇಳಿದರೆ ಭಕ್ತರ ಜೀವನದ ಕಷ್ಟಗಳೆಲ್ಲ ಕಳೆದು ಜೀವನ ಸುಲಭವಾಗುತ್ತದೆ ದುಷ್ಟಶಕ್ತಿಗಳಿಗೆ ಶಿಕ್ಷೆ ಸಿಗುತ್ತದೆ ಮತ್ತು ಮನಸ್ಸಿಗೆ ಧೈರ್ಯ ಲಭಿಸುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾ ಭಕ್ತಿಯಿಂದ ಜಪಿಸಿ ಅಥವಾ ಕೇಳಿ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೇಗಿದೆ ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಶಾಂತಿಯನ್ನು ಹೊಂದುವುದು ಹೇಗೆ ಎಂದು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಅಪೂರ್ಯಮಾನ ಪ್ರವಿಶಂತಿ ಕಾಂ ಪ್ರಶ್ವೇಶ ಶಾಂತಿ ಮಾಪ್ನೋತಿ ನ ಕಾಮಿ ಕಾಮಿ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಯಾವಾಗಲೂ ತುಂಬಲ್ಪಡುತ್ತಿದ್ದರೂ ಮೇರೆ ಮೀರಿದ ಸಮುದ್ರವನ್ನು ಜಲಸಮೂಹವು ಸೇರುತ್ತಿರುವಂತೆ ಸಕಲ ವಿಷಯಗಳು ಶಾಂತಿ ಕೆಡಿಸದೆ ಯಾವನನ್ನು ಸೇರುತ್ತವೆಯೋ ಅವನೇ ಶಾಂತಿಯನ್ನು ಹೊಂದುವನು ವಾಸನೆಗಳಲ್ಲಿ ಇಚ್ಛೆಯುಳ್ಳವನು ಶಾಂತಿಯನ್ನು ಹೊಂದಲಾರನು ಎಂದು ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ ಭಕ್ತರೇ ನೀವು ಚಾನೆಲ್ಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ನಮೋ ನರಸಿಂಹ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೇ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಸುಲಭೋ ಸುಲಭ अनन्यगतिकाणां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाणाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाराञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाराञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाणाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाणां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाराञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाणां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाणां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाणाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाराञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाराञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सलः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां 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 च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाराञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकाराञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकारां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानां दुर्दशो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाञ्च प्रभुर्भक्तैकवत्सरः सुलभो भक्तियुक्तानाम् दुर्दशो दुष्टचेतसाम् अनन्यगतिकानाम् च प्रभुर्भक्तैकवत्सरः